इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका साधना शर्मा आदौ मुख्यः वार्ताः प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना आत्मनिर्भर भारताय देशस्य संकल्पाः पुनरावृत्ताः राष्ट्रं संबोधयन् प्रधानमन्त्री राष्ट्रिय आंकिक स्वास्थ्य मिशन लक्ष्यानुसारेण सर्वेभ्यः स्वास्थ्य परिचय पत्राणि घोषितवान् विभिन्नानां क्षेत्राणां 7,000 परियोजनानां विकासाय घोषितं प्रधानमन्त्रिणा प्रधानमन्त्रिणा आश्वासितं यत् 1,000 दिवसेषु अन्तर्जाल सम्पर्क सूत्रम् अर्थात् ऑप्टिकल फाइबर इत्यनेन प्रत्येकं ग्रामः संयुक्तः भविष्यन्ति अपि च केन्द्रीय युव क्रीडा मन्त्री किरण रिजिजु फिट इंडिया यूथ क्लब इत्यस्य देशव्यापिनं प्रारम्भं कृतवान् इदानीं वार्ताः विस्तरेण प्रधानमन्त्री श्री नरेन्द्र मोदी 74वें स्वतंत्रता दिवसे रक्तदुर्गे भाषणं प्रदत्तवान् तेन आत्मनिर्भर भारते बलं प्रदत्तम् तेन प्रोक्तं यत् कुटुम्बेषु अपि एवं भवति एवं दृश्यते यत् यदा बालाः 20, 21 वा वर्षीयाः भवन्ति तदा गृहे ये वरिष्ठाः जनाः सन्ति ते तान् एवं वदन्ति यत् इदानीं भवन्तः स्वपादम् एव अवलम्ब्य स्थिरो भवत देशस्य स्वतन्त्रतायै अनन्तरं सम्प्रति 75 वर्षे वर्तते देशः इदानीं 75वें वर्षे प्रविशति कोरोना महारोगस्य समये 30+1 कोटि भारतीयाः आत्मनिर्भर भारतं कर्तुं संकल्पिताः सन्ति अस्माकं विश्वासः वर्तते यत् भारतं स्वस्वप्नं चरितार्थं करिष्यति भारतस्य नवीनं चिन्तनम् एतद् भवितव्यं यत् स्थानीयानां कृते स्वराः भवितव्याः लोकल के लिए वोकल भारतस्य 74वें स्वतंत्रता दिवसे प्रधानमन्त्री श्री नरेन्द्र मोदी देशवासिनां कृते राष्ट्रिय आंकिक स्वास्थ्य मिशन इत्यस्य पुरस्काराः प्रदत्तवन्तः इदं देशस्य स्वास्थ्य क्षेत्रे नवीना क्रान्तिम् आनेष्यति लद्दाखे चीनस्य सैनिकानां विरोधे संघर्षमानान् भारतीयान् वीरान् अपि ते स्मृतवान् तेन उक्तं यत् लद्दाखे जगत् अपश्यत् यत् भारतं स्वीयायै सम्प्रभुतायाः रक्षायै किं किं कर्तुं शक्नोति तेन कोरोना योद्धॄन् नतवन्तः कोरोनायाः असामान्ये समये सेवा परमो धर्मः अनया भावनया सह जीवनं न पश्यत् कार्येषु ते संलग्नाः सन्ति इदं महत् पर्व अस्माकं पुरस्तात् अस्ति यः दासीयः कालखण्डः आसीत् तथा तदपि न आसीत् यदा स्वतन्त्रतायै प्रयासाः न अभवन् तत्र प्राणाश्च समर्पिताः देशे निर्धनानां जनधन खाता इत्यत्र सहस्राः लक्षाः कोटिरूप्यकाणि स्थानान्तरितानि भवितुम् अर्हन्ति अद्य जल जीवन मिशन योजनायाम् इदानीं प्रतिदिनं 1,00,000 अपि अधिकेषु गृहेषु जलसम्पर्काः सन्ति मध्यमवर्गेभ्यः अवसराः स्युः प्राशासनिक हस्तक्षेपात् मुक्ताः स्युः तेन उक्तं यत् आत्मनिर्भर भारतस्य निर्माणे आधुनिकस्य भारतस्य निर्माणे नवभारतस्य निर्माणे समृद्धस्य सम्पन्नस्य भारतस्य निर्माणे देशस्य शिक्षायाः महत्वमस्ति अनेन चिन्तनेन सह देशस्य नवीना राष्ट्रिय शिक्षानीतिः प्राप्ता केन्द्रीय युव क्रीडा मन्त्री किरण रिजिजु अद्य स्वतन्त्रता दिवसस्य अवसरे नागरिकानां मध्ये स्वस्थतायाः वर्धनाय फिट इंडिया यूथ क्लब इत्यस्य देशव्यापी रूपेण प्रारम्भं कृतवान् एमएस धोनी सुरेश रैना च अन्ताराष्ट्रिय क्रिकेट इत्यतः संन्यासस्य घोषणां कृतवान् कोविड 19 स्वस्थीभूता मितिः 1.61%